प्रयत्नेन किं न साध्येत। रामानुजः सतारानगरे आसीत् देवरायः नाम महाधनिकः। तस्य गृहे रामः नाम बालकः सेवकत्वेन कार्यं करोति स्म। कदाचित् धनिकस्य हस्तक्षालनाय जलं यच्छतः रामस्य दृष्टिः धनिकस्य कर्णाभरणे पतिता। तस्मात् तेन दत्तं जलं धनिकस्य हस्ते न अपतत्। अतः क्रुद्धः धनिकः तम् अतर्जयत। तदा बालकः रामः क्षमायाचनां कुर्वन् अवदत्, क्षन्तव्यः अहं महोदय, मम दृष्टिः मौक्तिकखचिते भवदीये कर्णाभरणे आसीत् इत्यतः अयं प्रमादः जातः इति। रे मूर्ख, मम कर्णाभरणे यानि मौक्तिकानि सन्ति तेषु एकैकस्यापि मूल्यं सहस्राधिकरूप्यकात्मकम्। एतादृशानि धर्तुम् अपि भाग्यम् आवश्यकम्। निर्धनस्य तव तानि द्रष्टुम् अपि योग्यता नास्ति। धनिकः अवदत्, यदि नास्ति तर्हि सम्पादयिष्यामि। बालकः रामः अवदत्, रे मूर्ख शिखामणे, भिक्षुकः राजप्रासादवास स्वप्नं न पश्येत्। गच्छ, स्वकार्यं पश्य इति उपहासपूर्वकम् अवदत् धनिकः। तदा बालः रामः, महोदय, प्रयत्ने कृते किं न साध्येत। अहम् अद्यैव इतः निर्गमिष्यामि। मौक्तिकखचितकर्णाभरणधारणं कृत्वा एव भवन्तं द्रक्ष्यामि इति उक्त्वा ततः निर्गतवान्। कष्टेन प्रयाणं कुर्वन् सः काशीं गतवान्। तत्र न वासाय व्यवस्था न वा भोजनाय। तथापि रामः धैर्यच्युतिं न प्राप्तवान्। बहुधा प्रयत्नं कृत्वा सः कस्यचित् आचार्यस्य गृहे आश्रयं प्राप्तवान्। अध्ययने प्रवृत्तः सः कठिनपरिश्रमं कुर्वन् 12 वर्षाणि यावत् अधीत्य व्याकरणे, न्याये, वेदान्ते, अर्थशास्त्रे च प्रावीण्यं प्राप्तवान्। तस्य ख्यातिः सर्वत्र प्रसृता। तदीयां विद्वत्तां दृष्ट्वा पुणानगरीयाः विद्वांसः महत् आश्चर्यं प्राप्तवन्तः। पेशवाराजः तम् उच्चपदे नियुक्तवान्। शासकीयम् उच्चपदं निर्वहन् रामः कदाचित् सतारानगरम् आगतवान्। वार्धक्यं प्राप्तवान् धनिकः देवरायः एव तं स्वागतीकृत्य सत्कृत्य पूर्वतनघटनां स्मरन् क्षमायाचनां कृतवान्। तदा रामशास्त्री, महोदय, किं क्षमायाचनेन? यदि सा घटना न अघटिष्यत तर्हि अहम् अध्ययनाय प्रयासं न अकरिष्यम्। एताम् उन्नतस्थितिम् अपि न प्राप्स्यम्। मम अभ्युदयस्य कारणं भवान् एव। अतः मया एव भवते कृतज्ञता समर्पणीया इति वदन् विनयेन पादौ स्पृष्ट्वा देवरायं नमस्कृतवान्। देवरायस्य नेत्राभ्याम् आनन्दाश्रूणि निर्गतानि।